हरिः ओम्। श्रीमदखिलमहीमण्डलाचार्यवर्या गीतातत्त्वप्रतिबोधका सर्वोपनिषत्सारहृदया सर्वतन्त्रस्वतन्त्रा सनातनधर्मप्रवर्तका पराविद्याप्रतिपादका विद्यावेदवैद्यवारिविद्युदाहारप्रदाननिष्ठा सकलभुवनरोगदारिद्र्यानक्षरपरिहारका भारतभूमण्डलविश्वगुरुस्थानप्रतिष्ठापनाचार्या अहेतुकदया सागरा गोसंरक्षका विश्वमानवस्वरूपे वसुधैव कुटुम्बकमहावाक्यप्रचारका श्रीमणियाळनारायण भट्टध्येय साक्षात्कारका सहस्राधिकमन्दिरसमर्थका शताधिकचिकित्सालय परिवर्धका अखिल कर्णाटक गुरुकुल प्रतिष्ठापनाचार्य श्री सत्यसाई मानवाभ्युदय विश्वविद्यालय संस्थापनाचार्य वेदनाद वैद्यादि विद्या गुरुकुल संस्थापनाचार्य वर्य लोककल्याणार्थमनेक यज्ञयाग होमादि प्रवर्तका अखिल भुविमण्डल परिव्राजकाचार्य वर्य सर्वभक्तजनैः सम्मानिता श्री सत्यसाई रामान्दोलनस्याग्रगामी श्री सत्यसाई ग्रामोद्धारक मुद्देनहळ्ळिपुरवराधीश्वर पञ्चगिरिक्षेत्रवासी श्री उमामहेश्वर पादपद्माराधक श्री सदाशिवानुग्रहीत साई परम्परा प्राप्ता श्रीमत्समर्थ सद्गुरु श्रीमच्छिरडी साईनाथ महास्वामिना हृत्कमल संजाता श्रीमत्समर्थ सद्गुरु श्रीमद्भगवत् सत्य साई बाबा महास्वामिना हृत्कमल संजाता श्रीमत्समर्थ सद्गुरु श्री सत्य साई पाद पद्माराधका श्रीमन्मधुसूदन साई महास्वामिना चरणारविन्दयोः साष्टांग प्रणामान् समर्पयामः। सदाशिवसमारम्भां सत्यसाई गुरुमध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्पराम्। ब्रह्मज्ञानं समधीत्य जीवने पर्युपास्य च सर्ववेदान्ततत्त्वज्ञं तं वन्दे मधुसूदनम्। वेदान्त विज्ञान सुनिश्चितार्था संन्यास योगाद्यतय शुद्ध सत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे। धर्मं विपापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यः सकृस्तम् तत्रापि दहरं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम्। यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। साईश्वराय विद्महे गुरुदेवाय धीमहि तन्नो मधुसूदनः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्री साईश्वरार्पणमस्तु।